महामृत्युञ्जयस्तोत्र ॐ अस्य श्रीसदाशिवस्तोत्रमन्त्रस्य मार्कण्डेयऋषिः अनुष्टुपछन्दः श्रीसाम्ब सदाशिवो देवतः गौरीशक्ति मम सर्वारिष्टनिवृत्तिपूर्वकशरीरारोग्यसिद्ध्यर्थे मृत्युञ्जयप्रीत्यर्थे च पाठे विनियोगः ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठं मुमापतिं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निर्भयं प्रभुं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति कालकन्थं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसादेवं किन्नो करिष्यति वामदेवं महादेवं शंकरं शूलपाणिनं नमामि शिरसादेवं किन्नो करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किन्नो नो करिष्यति गङ्गाधरं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किन्नो मृत्यु करिष्यति भस्मदुलितसर्वाङ्गं नागाभरणभूषितम् नमामि शिरसा शिरसादेवं किन्नौ मृत्युकरिष्यति आनन्दं परमानन्दं कैवल्यपददायकं नमामि शिरसा शिरसादेवं किन्नो मृत्युकरिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किन्नो मृत्युकरिष्यति प्रलयस्थिति कर्तारमादि कर्तारमीश्वरं नमामि शिरसा देवं किन्नो मृत्युकरिष्यति मार्कण्डेयकृतस्तोत्रं यत्पठे यक चिवसन्धिनो तस्य मृत्युभयं नास्ति सत्यं सत्यं वदाम्यहम् सत्यं सत्यं पुनः सत्यं सत्यम सत्यमेतदिहोचते प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं देवं चतुर्थं वृषभध्वजं पञ्चमं शूलपाणिञ्च षष्ठकामाग्निनाशनं सप्तमं देवदेवेशं श्रीकन्थम् च नवं ईश्वरं चैव दशमं पार्वतीश्वरं एकादशं चैव द्वादशं शिवमेव च एतद्वादशनामानि पठेन्नरा ब्रह्मघ्नश्च कृतघ्नश्च गुरुणः गुरुतल्पगः सुरापानं कृदग्नश्च अततायी च मुच्यते बालस्य घातकश्चैव स्तौती च वृषभध्वजं मुच्यते सर्वपापेभ्यो च गच्छति इति श्रीमहामृत्युञ्जयस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु श्रीस्वामी समर्थ